ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Sriman Narayaneeyam Dashakam 24। हिरण्याक्षे हिरण्याक्षे पोत्रि प्रवरवपुषा पोत्रि प्रवरवपुषा देव भवता देव भवता। हिरण्याक्षे पोत्रि प्रवरवपुषा देव भवता। हिरण्याक्षे पोत्रि प्रवरवपुषा देव भवता। हते शोक क्रोध ग्लपित धृतिः। हते शोक क्रोध ग्लपित धृतिः। एतस्य सहजः एतस्य सहजः। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हिरण्याक्षे पोत्रि प्रवरवपुषा देव भवता। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हिरण्याक्षे पोत्रि प्रवरवपुषा देव भवता। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुः हिरण्यप्रारम्भः कशिपुः। अमर अराति सदसि अमर अराति सदसि। हिरण्यप्रारम्भकशिपुः अमराराति सदसि। हिरण्यप्रारम्भकशिपुः अमराराति सदसि। प्रतिज्ञाम् आतेने प्रतिज्ञामातेने तव किल वधार्थं तव किल वधार्थं मधुरिपो मधुरिपो। प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो। प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो। हिरण्यप्रारम्भकशिपुः अमराराति सदसि। प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो। हिरण्यप्रारम्भकशिपुः अमराराति सदसि। प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो। हिरण्याक्षे प्रोति प्रवरवपुषा देव भवता। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हिरण्यप्रारम्भकशिपुः अमराराति सदसि। प्रतिज्ञामेतेने तव किल वधार्थं मधुरिपो। हिरण्याक्षे पोत्रि प्रवरवपुषा देव भवता। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हिरण्यप्रारम्भकशिपुरमराराति सदसि। प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो। हिरण्याक्षे पोत्री प्रवरवपुषा देव भवता। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमराराति सदसि। प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो। हिरण्याक्षे पोत्री प्रवरवपुषा देव भवता। हते शोक क्रोध ग्लपित धृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमराराति सदसि। प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो।